सखा हमारे। पितु मात स्वामी सखा हमारे। हे नाथ नारायण वासुदेवा, श्री कृष्ण गोविंद हरे मुरारी। हे नाथ नारायण वासुदेवा, गोविंद मेरी यही प्रार्थना है। गोविंद मेरी गाइए मिलकर के सभी। यही प्रार्थना है। हे गोपाल मेरी यही प्रार्थना है। गोपाल मेरी यही प्रार्थना है। भूलूं तुम्हें ना कभी मुरारी, श्री कृष्ण गोविंद हरे मुरारी। हे नाथ नारायण वासुदेव, कृष्ण हरे मुरारी, हे नाथ नारायण वासुदेव। ॐ ॐ हरिः ॐ मा स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ पयः पृथिव्यां पय ओषधीषु पयो दिव्यन्तरिक्षे पयोधाः, पयस्वतीः प्रदिशः सन्तु महजम्मा। ॐ विष्णोर्विराटमसि विष्णोः शनपत्रेस्तो विष्णोः स्योरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णो वैत्वा। ॐ ॐ हरिः ॐ मा अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवता वशवै देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ॐ द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। बोलिए वेद व्यास भगवान की जय।